నమస్కారం చేసుకోండి.
नेत्राय घोर संहार
केभ्यः जाते अंगस्पुरे दृष्टिनीरोषाः येषां पुरुषाणां निजान्तिगुणां माभे मारोहो येषां चित्रामदो यारे चित्रामदोष्वास्ताहेवी स्वाहास्पदेन्द्रस्पुरेणस्वं स्कन्धनापुरं पुराणोपलोकनोपलस्मिच्छन्ति आनन्दादेवदे यच्छन्द्रोस्तमनराजदेविदानस्यामवरद्रक्तानाविष्मानो गोषमानो अस्ते गुरुविजः ईरान्मानोर्कराणयोपदे अविष्मन्तो अन्वधानदेवदे आराध्य गोपनगरवो दक्षिणेच्छरद्वीरारसन्नमस्मेदेस्तु तत्सायनो हरिदेव प्रोक्तः नष्टकैतद्विपदाः सहस्रञ्जा प्रसञ्जवाः प्रजन्महेतरोऽन्यवस्मञ्जवाः सहस्रार्धहस्रावाहवो समहेतरः सहस्रयोगने सम्पादन्महे अस्मिन् महत्यर्महे सर्वाधाः समाजाः इलग्रीवान् ये वृक्षेस्मिञ्जरा इलग्रीवान् सर्वान् मृत्यवे स्वाहा मृत्यवे स्वाहा शान्तकः तेनान्नेनाप्य स्वाहा
सदाचितलिङ्गम् परमपदं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् लिङ्गाष्टकमिदं पुण्यं यः पठे शिवसंविदौ शिवलोकमवाप्नोति शिवेन सममोदते। इति श्रीलिङ्गस्मङ्गलाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय नमः शिवाय नमः शिवाय। పాప పాడుతుంది పాప విని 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 చందన చర్చితాయ నందీశ్వర మందార పుష్యప పుష్పసూజితాయ తస్మై మకారాయ నమః శివాయ శివాయ నమః శివాయ నమః శివాయ నమః శివాయ शिवाय गौरीवदनाय सूर्याय नीलकण्ठाय वृषध्वजाय तस्मै शिवाय नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय नमः पद्मासनवारि हरिलक्ष्मी वेङ्कटेश्याम्बरि श्यामलाक्षी गमगरि सरि सरि गमागरि गसपसनि सा नी पसागरि निगरि नी पसागरि पद पम पम गमगरि सरि सनि सनि पदनि सा शक्ति सहित गणपतिं सेवितं विरक्त सकल मुनिवर सुरराजविष्टं भक्तानि पोषकं भवसुतं विनायकं भक्तिमुक्तिप्रदं भूषितङ्गं रक्तपादम्बुजं भवयामि भक्तिमुक्तिप्रदं भूषितङ्गं रक्तपादम्बुजं भवयामि। Good job. Good job. पुरुषं जगत् स्वाहा शिवेन वचसात्वागिरिसाक्षावदामसि सर्वमिद्यगतयक्ष्मको सुमना असत् स्वाहा अध्यवोदधिभक्ता प्रथमो दैव्याभिषको अहेकश्च सर्वाञ्जम्भयन् सर्वाश्चयानुधान्य स्वाहा असो यस्ताङ्गोर्गणपदभ्रस्तु मङ्गलः ये देवागो रुद्रा अभितो भिक्षुश्रुताः सहस्रशो वैशा कुम्भेण धीमहे स्वाहा असंयो वदर्पजने नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेधुजे अतो रेहस्य सत्त्वानो हन्तेभ्यो करन्नमः स्वाहा प्रपञ्च
धर्मरस्वमुभयोरात्रियोज्याम् राष्ट्रदेहस्तैषवः पराता भगवोपस्वाहा अपदत्यधनस्वर्गं सहस्राक्षते शुभे निषेधकल्याणाम् मुखा शिवो नः सुमना भव स्वाहा विद्यन्धरः कवर्तिनो विशल्यो बाणवागूता अने जन्मस्येषव आभुरस्य निषन्दधि स्वाहा याते हेतुर्मे दुष्टमहस्ते बभूवते धनुः यास्मान्विश्वरस्त्वमयक्ष्मया परिभुज स्वाहा नमस्ते अस्मायुधायाना तदाय धृष्णवे उभाभ्यामुदते नमो बाहुभ्याम् तव धन्वने स्वाहा वरदे धन्वनो हेतिरस्मान् गृणक्त विश्वतः अधोरेषुधिस्तवारे अस्मन्निधियो हरिकेशेभ्यः पशूनाम् पतये नमः स्वाहा नमस्तस्मिञ्जराय त्रिदेवदेवधीनाम् पतये नमः स्वाहा नमो वभ्युषाय विव्याधिनेन्द्राणाम् पतये नमः स्वाहा नमो हरिकेशायोपवीतिने पुष्टानाम् पतये नमः स्वाहा नमो भवस्य हेत्यै जगताम् पतये नमः स्वाहा नमो रुद्राय ददाविने क्षेत्राणाम् पतये नमः स्वाहा नमः सूताय हन्याय वनानाम् पतये नमः स्वाहा नमो रोहिताय स्थपतये वृक्षाणाम् पतये नमः स्वाहा नमो मन्त्रणे वाणिजाय कक्षाणाम् पतये नमः स्वाहा नमो भवद्वयेवानाम् पतये नमः स्वाहा नमस्कृताभ्यो जिघागोदभ्यो मुष्कदाम् पतये नमः स्वाहा नमो शिवभ्यो नक्तञ्जरभ्यः प्रकृन्दानाम् पतये नमः स्वाहा नमो उष्णीषणे गिरिजराजकुलञ्जानाम् पतये नमः स्वाहा नमैषुभ्यो धष्टमो नमः स्वाहा नमस्त्वमभ्यो जाग्यभ्यष्टमो नमः स्वाहा नमस्तिष्ठभ्यो धावभ्यष्टमो नमः स्वाहा नमस्सभाभ्यः सभापतिभ्यष्टमो नमः स्वाहा नमो अश्वेभ्यो श्रवतिभ्यष्टमो नमः स्वाहा व्याधिनीभ्यो विविध्यन्तेभ्यष्टमो नमः स्वाहा नमो गणाभ्यस्त्रगोहतेभ्यष्टमो नमः स्वाहा गणपतिभ्यष्टमो नमः स्वाहा नमो विरूपेभ्यो विश्वरूपेभ्यष्टमो नमः स्वाहा नमो महद्भ्यः क्षुल्लकेभ्यष्टमो नमः स्वाहा नमो रथेभ्यो रथेभ्यष्टमो नमः स्वाहा नमो रथे नमः क्षेत्रुभ्यः सङ्ग्रहेतृभ्यष्टमो नमः स्वाहा नमस्तक्षभ्यो रथकारेभ्यष्टमो नमः स्वाहा नमः कुलालेभ्यः कर्मारेभ्यष्टमो नमः स्वाहा भ्यष्टपतिभ्यष्टमो नमः स्वाहा नमो भवानि च रुद्राणि च स्वाहा नमः शर्वाणि च पशुपतये च स्वाहा नमो नीलग्रीवाय च शितिगन्धाय च स्वाहा नमो गिरिजाय च शिपिविष्टाय च स्वाहा नमो मेढष्टमाय च शुमते च स्वाहा नमो ह्रस्वाय च वामनाय च स्वाहा नमो बृहते च वर्षीयते च स्वाहा नमो वृद्धाय च संवृद्धने च स्वाहा
नमः पागुंधव्याय रस्याय स्वाहा नमः शुष्याय हरित्याय स्वाहा नमो लोप्याय लोप्याय स्वाहा नमः ऊर्व्याय सूर्व्याय स्वाहा नमः पर्ण्याय वर्णहत्याय स्वाहा नमो भगुरवाणाय विघ्नते स्वाहा नमः आख्यरते प्रख्यरते स्वाहा नमो भक्तिर्गेभ्यो देवानागो हृदयेभ्यः स्वाहा नमो विक्षीणकेभ्यो देवानागो हृदयेभ्यः स्वाहा नमो विचिन्मत्केभ्यो देवानागो हृदयेभ्यः स्वाहा नमः आनिर्हतेभ्यो देवानागो हृदयेभ्यः स्वाहा नमः आमीमत्केभ्यो देवानागो हृदयेभ्यः स्वाहा नामेषां पशूनां माभेर्माधो स्वाहा काले रुद्रशिवाधनो शिवा स्वाहा भेषती शिवा रुद्रस्य भेषती तया नामृतदेवसे स्वाहा इमानो रुद्राय तपसे क्षेत्रीराय प्रभरामहे वदुम् यथाश्रमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्नना दुर्ग स्वाहा मृणानो रुद्रोदभवे क्षेत्रीराय नमसा विधेमते यच्छन्तयोश्चमनुरायिरे विलासश्यामदोरुद्रप्रणीतौ स्वाहा मानो महान्तप्रतमानोर्भरं मानौक्षन्तप्रतमानौक्षितम् मानवधे पितरं मोदमातरं प्रियामानस्तनुवो रुद्रवीरिषः स्वाहा मानस्तोके तनये माहादिशिवानो दोषमानो अश्वेश्वरीरिषः वीरान्मानो रुद्रभामितो वधीरः विश्वमिन्दो नमसा विधेमते स्वाहा आरात्ते गोघ्नमनपूर्यज्ञे क्षेत्रीराय सुम्नमस्मेते अस्तु रक्षातनामधितदेव प्रोक्यथा च शर्म यत्सद्विवरः स्वाहा येषाम्मावनिषपदेभ्यो दशप्रादेर्दशक्षिणादशप्रतीदेर्दशोदीदेर्दशोद्भासेभ्यो नमस्ते नामृतयन्तदेवं विष्णोस्तनोत्ते चलम्बोजम्भे तथा विस्वाहा नमो रुद्रेभ्यो दिवेशां वर्षमिधवस्तेभ्यो दशप्रादेर्दशक्षिणादशप्रतीदेर्दशोदीदेर्दशोद्भासेभ्यो नमस्ते नामृतयन्तदेवं विष्णोस्तनोत्ते चलम्बोजम्भे तथा विस्वाहा राजस्तमे प्रथमस्तमे प्रियदिष्टमे प्रसदिष्टमे धीरिष्टमे कृतष्टमे सरष्टमे श्लोकष्टमे श्रावष्टमे सुदिष्टमे ज्योतिष्टमे तुष्टमे प्राणष्टमे मानष्टमे व्यानष्टमे दुष्टमे चित्तञ्चमे आधीनञ्चमे वाक्चमे मनष्टमे दिक्षुष्टमे श्रोत्रञ्चमे दक्षष्टमे वरञ्चमे ओजष्टमे सहष्टमे आयुष्टमे जराचमे आत्माचमे धनोष्टमे शर्मचमे वर्मचमे ज्ञानचमे स्थानचमे परोगुंसितमे श्रीरामचमे स्वाहा विष्णुभ्यामिदं नमः आधिपत्यञ्चमे मन्यश्चमे भागश्चमे मश्चमे भष्टमे देवाचमे महिमाचमे वलिमाचमे प्रतिमाचमे भस्माचमे ग्राहुजाचमे वृद्धञ्चमे वृद्धिश्चमे सत्यञ्चमे श्रद्धाचमे जगच्चमे धनञ्चमे मशश्चमे द्विषश्चमे क्रीडाचमे मोदश्चमे दातञ्चमे जनिष्यमानञ्चमे सोक्तञ्चमे चतुरञ्चमे नित्यञ्चमे वेद्यञ्चमे भूतञ्चमे भविष्यञ्चमे सुगञ्चमे सुपदञ्चमे अर्धञ्चमे दुर्गञ्चमे यश्चमे श्रीसञ्चमे श्रवश्चमे श्यामञ्चमे लोहञ्चमे कृष्टमे आवश्चमे वीरहश्चमे औषधयश्चमे कृष्टवत्स्यञ्चमे कृष्टवत्स्यञ्चमे ग्राम्याश्चमे भषवारण्याश्च यज्ञेन कल्पन्तां व्यक्तञ्चमे वित्तिष्टमे भूतञ्चमे भूतिष्टमे वसतमे वसतिष्टमे कर्मचमे शक्तिष्टमे अर्थश्चमे हेमश्चमे युधिष्टमे गतिष्टमे स्वाहा देवताभ्य इदं नमः अक्षिष्टमे इंद्रश्चमे सोमश्चमे इंद्रश्चमे इंद्रश्चमे सरस्वतीश्चमे इंद्रश्चमे भूषाश्चमे इंद्रश्चमे बृहस्पतिश्चमे इंद्रश्चमे मित्रश्चमे इंद्रश्चमे वरुणश्चमे इंद्रश्चमे कृष्णाश्चमे इंद्रश्चमे धाताश्चमे इंद्रश्चमे विष्णुश्चमे इंद्रश्चमे शिरोजमे इंद्रश्चमे मरुतश्चमे इंद्रश्चमे विश्वेश्चमे देवा इंद्रश्चमे पृथिवीश्चमे इंद्रश्चमे अंतरिक्ष
वक्षं च महेन्द्रश्च मे ज्योश्च महेन्द्रश्च मे ऋषश्च महेन्द्रश्च मे मूर्धा च महेन्द्रश्च मे प्रजापतिश्च महेन्द्रश्च मे ज्ञानो यज्ञेन कल्पतां चक्षुर् यज्ञेन कल्पतां विश्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां देवताभ्येदं नमः एकादश मे तिस्रश्च मे पञ्चदश मे सप्तदश मे नवदश मे एकादश मे त्रयोदश मे पञ्चदश मे सप्तदश मे नवदश मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशतिश्च मे त्रयस्त्रिंशतिश्च मे चतुस्रश्च मे चौदश मे द्वादश मे षोडश मे विंशतिश्च मे द्विविंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशतिश्च मे चतुर्विंशतिश्च मे चत्वारिंशतिश्च मे चतुश्चत्वारिंशतिश्च मे अष्टाचत्वारिंशतिश्च मे वाजश्च प्रथमश्चाभिजश्च कृतश्च सुवश्च मूर्धाजव्यश्च भुवनश्च भुवनश्चाधिपतिश्च स्वाहा देवताभ्यै नमः देवहोर्मुणर्यज्ञमेर्बृहस्पतिरक्थामदानजगोजदर्विश्वे देवास्तोक्तमाजप्रति
बोल यज्ञेश्वर भगवान की जय। बोल यज्ञेश्वर भगवान की जय। बोल यज्ञेश्वर भगवान की जय। नमः पार्वती पतये। बोला शंकर भगवान की जय। అరే ఓ జంగమా విభూది లింగమా పక్కన పార్వతమ్మ తలపై గంగమ్మ. అరే ఓ జంగమా మెడలో సర్పమా బూడిద దేహమా సిగలో సందమామ. సృష్టిని సృష్టించగా తొలిగా పుట్టావట మాఘ మాసమున మళ్ళీ పుట్టావట. బ్రహ్మ విష్ణువుల తగువును తెచ్చావట మహాశివరాత్రిగా మహిలో నిలిచావట.
तस्मै सरस्वती दुहे क्षेदकं सर्वमधोदकम् पावमाने स्वस्नान्ये नमः ध्यानपतये नमः नमो वृक्षेभ्यो नमः हरिकेशेभ्यो नमः नमस्ताराय नमः नमः शम्भवे नमः मयोभवे च नमः नमः शङ्कराय च नमः मयस्कराय च नमः ॐ नमः सहमानाय नमः निर्व्याधिने नमः आव्याधिनीनां पतये नमः ॐ भवागदेवाय नमः ॐ शर्वागदेवाय नमः ॐ ईशानागदेवाय नमः ॐ पशुदेवदेवाय नमः ॐ रुद्रागदेवाय नमः ॐ उग्रागदेवाय नमः ॐ भीमागदेवाय नमः ॐ महादेवदेवाय नमः ॐ भवस्देवस्य पत्नी नमः ॐ शर्वस्देवस्य पत्नी नमः ॐ ईशानस्देवस्य पत्नी नमः ॐ पशुदेवदेवस्य पत्नी नमः ॐ रुद्रस्य देवस्य पत्नी नमः ॐ उग्रस्य देवस्य पत्नी नमः ॐ भीमस्य देवस्य पत्नी नमः ॐ महदेवस्य पत्नी नमः ॐ निधनपतये नमः निधनप्रान्तिकाय नमः ॐ ऊर्ध्वाय नमः ॐ संसर्गाय नमः ॐ हिरण्याय नमः ॐ हिरण्यलिङ्गाय नमः ॐ सुवर्णाय नमः ॐ सुवर्णलिङ्गाय नमः ॐ दिव्याय नमः ॐ दिव्यलिङ्गाय नमः ॐ भवाय नमः ॐ भवलिङ्गाय नमः ॐ सर्वोमात्माय नमः ॐ आत्मलिङ्गाय नमः ॐ परमाय नमः ॐ परमलिङ्गाय नमः ॐ शिवाय नमः महेश्वराय नमः ॐ शम्भवे नमः विनायकाय नमः ॐ ऋषिकेशराय नमः ॐ वामदेवाय नमः ॐ विरूपाक्षाय नमः ॐ कवर्दिने नमः ॐ नीललोहिताय नमः ॐ शङ्कराय नमः ॐ भवाय नमः ॐ सर्वाय नमः ॐ त्रिलोकेशाय नमः ॐ श्रीगन्धाय नमः ॐ शिवाप्रियाय नमः ॐ उग्राय नमः ॐ कपालिने नमः ॐ कामार्जय नमः ॐ अन्धकासुरसूधराय नमः ॐ गङ्गाधराय नमः ॐ ललाटाक्षाय नमः ॐ कालकालाय नमः ॐ कृपाधरे नमः ॐ भीमाय नमः ॐ परशुहस्ताय नमः ॐ मृगपालने नमः ॐ जटाधराय नमः ॐ कैलासवासने नमः ॐ कवचने नमः ॐ कठोराय नमः ॐ त्रिपुरान्तकाय नमः ॐ मुसाद्विलोचनाय नमः ॐ अभिषेक नमः ॐ यज्ञबलाय नमः ॐ सोमाय नमः ॐ मन्दभक्ताय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ॐ जननाथाय नमः ॐ प्रतापतरे नमः ॐ हिरण्यरेतसे नमः ॐ दुर्धर्षाय नमः ॐ गिरीशाय नमः ॐ गिरीशाय नमः ॐ अनघाय नमः ॐ भुजङ्गभूषणाय नमः ॐ भर्गाय नमः ॐ नमो वयं श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तत्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तःकरति भूतेषु
गुहायां विश्वमूर्तिषु संयज्ञस्त्वं वशत्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः तन्तदापावो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सुवरो योपाम् पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवते चन्द्रमा भावां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वापामायतनम् आयतनवान् भवति योऽग्निरागतनं वेद आयतनवान् भवति योपामागतनं वेद आगतपश्यतपदागतनं वेद आगतनवान् भवति एवं वेद योपामागतनं वेद आगतनवान् भवति आपो वै नक्षत्राणामागतनं नवान् भवति आपो वै पर्जन्यस्यागतनं आगतनवान् भवति एवं वेद योपामागतनं वेद आगतनवान् भवति संवत्सरो वा अपामागतनम् आगतनवान् भवति यः संवत्सरस्यागतनं वेद आगतनवान् भवति आपो वै संवत्सरस्यागतनम् आगतनवान् भवति यागे मृदत्वमानशो परेण नाकं निहितं गुहायां विभ्राजते तद्विदुरो विशन्ति वेदान्तविज्ञानसनिश्चितार्थाः सन्न्यायेश्वरः साङ्गसपरिवारोः वेदोक्तसुवर्णदिव्या मन्त्रोष्ठामे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः राहि मां कृपयामे वाशरणागतवत्सर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर श्री उमापूजं सम्पूर्णतां याधि सद्यो वन्दे परमेश्वरं చెప్పండి మంత్రహీనం క్రియాహీనం భక్తిహీనం పరమేణ సహాయేన ఆచరిత మహాన్యాస పూర్వక ఏకాదశ రుద్ర వార అభిషేక సహిత ఏకాదశ రుద్ర హవన సహిత యథాశక్తి अर्चनेन भगवान् सर्व आत्मकः एतत् फलं परमेश्वरः अर्पणम् अस्तु శుభం ఎలా వస్తుందో అశుభం కూడా రావస్తున్నారు కాబట్టి మనం చేసిన ఫలితాన్ని మొత్తం పరమేశ్వరుడికి అర్పించేసి మనకి ఏం కావాలో స్వామివారిని కోరుకో అలా మంచిగా నమస్కారం చేసుకొని మీ మనసులో ఉన్న కోరికని స్వామివారికి విన్నపించుకోండి హర నమః పార్వతీపతయే హర హర మహాదేవ హర